श्रीनृसिंहं कवचस्तोत्रम्। नरसिंहं कवचं वक्षे प्रह्लादनोदितं पुरा सर्वरक्षाकरं पुण्यं सर्वोपद्रवनाशनम् सर्वसम्पत्करं चैव स्वर्गमोक्षप्रदायकम् ध्यात्वा नृसिंहं देवेशं हेमसिंहासनस्थितं विवृताशं त्रिनयनं शरदिन्दुं समर्प्रभं लक्ष्म्यालिङ्गितवामाङ्गं विभूतिभिरुपाश्रितं चतुर्भुजं कोमलाङ्गं स्वर्णकुण्डलशोभितं श्रीरोजशोभितोरकं रत्नकेयूरमुद्रितं तप्तकाञ्चनसङ्काशं पितनेमलवासनम् इन्द्रादिशुरमौलिस्थ स्फुरन्माणिक्यदीप्तिभिः विराजितपदद्वन्द्वं शङ्खचक्रादिहेतिभिः गुरुत्मता च विनयात स्तूयमानं मृदान्वितं स्वहस्तकमलसंवासं कृत्वा तु कवचं पठेत्। नृसिंहो मे शिरः पातु लोकरक्षात्मसम्भव सर्वगोपीस्तम्भवासः फालं मे रक्षतु ध्वनन्। नरसिंहो मे दशो पातु सोमसूर्याग्रिलोचन श्रुति मे पातु नरहरि मुनिर्वार्यास्तु ते प्रिय। नासां मे शिवनासास्तु मुखं लक्ष्मीमुखप्रिय सर्ववित्ताधिपः पातु नृसिंहं रसना मम वक्तं पात्विदुवदनः सदा प्रह्लादवन्दितः। नृसिंहः पातु मे कण्ठं स्कन्धौ भूभरणां कृत दिव्यास्तशोभितभ्रुजो नृसिंहः पातु मे भुजौ करो मे देववरदो नृसिंहः पातु सर्वदा हृदयं योगिसाद च निवासं पातु मे हरि। मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारयन् नाभिमं मे पातु नो हरि स्वनाभि ब्रह्मसस्तुतः। ब्रह्माण्डकोटयकण्ट्यां यस्यासौ पातु मे कटिं गृह्यं मे पातु गृह्याणां मन्त्राणां गृहरोपधृत्। उरुमनो भव पातु जानुनी नररूपधृत् जङ्घे पातु दराभार हस्तायोषौ नृकेसरी। सुरराज्यप्रदः पातु पादौ मे नृहरीश्वर सहस्रशीर्णा पुरुषः पातु मे सर्वसस्तनु। महोगः पूर्वतः पातु महावीराग्रजोऽग्रितः महाविष्णुर्दक्षिणे तु महाजालस्तु नीलतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतो मुखः। नृसिंहः पातु वायव्यां सौम्याभूषणविग्रहः ईशान्यां पातु भद्रो मे सर्वमङ्गलदायक। संसारभयदः पातु मृत्युर्न केसरी। इन्द्रनृसिंहकवचं प्रह्लादमुखमण्डितं भक्तिमान्य पठे नित्यं सर्वपापैः प्रमुच्यते। पुत्रवान् धनवान् लोके दीर्घायुरुपजाय अयं कामयते कामं ततं प्रकोच्य संशयम्। सर्वत्र जयवाप्नोति सर्वत्र विजयी भवेत्। भूम्यन्तरिक्षदेवानां ग्रहाणां विनिवारणं ऋषिकोरगं शम्भुर्विशापहरणं परम्। ब्रह्मराक्षसयक्षाणां दुरोत्सारणकारणम्। पूजेतालापत्रे वा कवचलिखितं शुभं करमूले धृतयेन सिद्धयेयु कर्मसिद्धय। देवासुरमनुष्येषु स्वं स्वमेव जयं लभेत। एकसन्ध्यं त्रिसन्ध्यं वा यः पठे नियतो नर। सर्वमङ्गलमाङ्गल्यं भुक्तिं मुक्तिं च विन्दति। द्वात्रिंशति सहस्राणि पाठाच्छुद्धात्मभिर्नुभिः। कवचस्यास्य मन्त्रस्य मन्त्रसिद्धः प्रजायते। आयेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणम्। तिलकं विभूयादस्तु तस्य गृहभयं हरेत्। त्रिवारं जपमानस्तु दत्तं भार्याभिमस्तच। प्रायसिक्तं नरमन्त्रं नृसिंहध्यानमाचरेत्। तस्य रोगाः प्रणश्यन्ति ये चैषु कुक्षिसम्भवा। किमन्त्रबहुनोक्तेन नृहसन्दशो भवेत्। मनसा चितं तं यस्तु तस्याप्रोच्च संशय। गर्जतं गर्जयन्तं निजभुजपटलं स्फोटयन्तं हरन्तं दीप्यतं तापयन्तं दिवि भुवि दितिजं क्षेपयन्तं रसन्तं कृतन्तं रोषयन्तं दिशि दिशि सततं संभरतं हरतं वीक्षन्तं धृणयन्तं कर निकरशैतदिव्यसिंहं नमामि। इति प्रह्लादपोक्तं नरसिंहकवचं सम्पूर्णम्।